विदुषां देवा देवा विदुषां विदुषां देवा अविदुष्टरासो विदुष्टरासो देवा विदुषां विदुषां देवा अविदुष्टरासः देवा अविदुष्टरासो विदुष्टरासो देवा देवा अविदुष्टरासः अविदुष्टरास इत्यविदुः तरासः अग्निष्टत्तदग्निरग्निष्टद्विश्वं विश्वं तदग्निरग्निष्टद्विश्वं तद्विश्वं विश्वं तत्तद्विश्वमा विश्वं तत्तद्विश्वमा विश्वमा विश्वं विश्वमा पृणाति पृणात्या विश्वं विश्वमा पृणाति आपृणाति पृणात्या पृणाति विद्वान् विद्वान् पृणात्या पृणाति विद्वान् पृणाति विद्वान् विद्वान् पृणाति पृणाति विद्वान् येभिर्विद्वान् पृणाति पृणाति विद्वान् येभिः विद्वान् येभिर्विद्वान् विद्वान् येभिर्देवान् देवान् येभिर्विद्वान् विद्वान् येभिर्देवान् येभिर्देवान् देवान् येभिर्देवागुं ऋतुभिर्देवान् येभिर्देवागुं ऋतुभिः देवागुं ऋतुभिर्देवान् देवागुं ऋतुभिः कल्पयाति कल्पयात् ऋतुभिर्देवान् देवागुं ऋतुभिः कल्पयाति ऋतुभिः कल्पयाति कल्पयात् ऋतुभिः कल्पयाति ऋतुभिरित्युतुभिः कल्पयातीति कल्पयाति शतमानं भवति शतायुः पुरुषः शतेन्द्रियः आयुष्येवेन्द्रिये प्रतिष्ठति हरिः ओम् Oh